मन्दारमिन्दिरानन्दकन्दनम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गम्भरेः पुलकभूषणमाश्रयन्ति मृङ्गाङ्गनेव मुकुलाभरणं तमालम् पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा वदने मुरारे प्रेमत्रपाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि सहोदर इन्दीवरोदरसहोदरमिन्दिरायाः अमीलिताक्षमधिगम्यमुदा मुकुन्दा नन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनीकपद्मनेत्रम् करस्थितकनिकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुतालि ललितोरसि धाराधरे स्फुरति या तटिदङ्गने वा मातः समस्तजगतां महनीयमोती भद्राणि मेदिसतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हा, हारावळीव हरिनीलमयी विभाति भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनि मन्मधीना पते तदिह मन्थरमेक्षणाथं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गा सिसौ विषण् दुष्कर्मघर्ममपनीय चिराय दू नारायणप्रणयिनी नयनाम्भुवाः रिष्टा विशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्ति विष्टपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम् ृष्टिं प्रशिष्ट मम पुष्करविष्टरायाः गीदेवतेति गरुड्वजसुन्दरीति सेकम्भरीति शशिशेखरवल्लभेति से से सृष्टिस्थितिप्रलयकेलिषु संस्थिता नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोस्तु शुभकर्मफलप्रसूत्ये रत्यै नमोऽस्तु रमणीय गुणार्णवायै शिक्ते नमोस्तु शतपत्र निकेतनाय पुष्टे नमोस्तु पुरुष ल्लभायै नमोस्तु नालीकनिभाननाय नमोस्तु दुग्धो दधिजन्मभूम्ये नमोस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोस्तु, नमोस्तु हे ీకాయ నమోస్ భూమండల నాయకాయే నమోస్ దేవాదిదయా పరాయ నమోస్ సేహాయుధ వల్లభాయే నమోస్ దేవీ భృగునందయే नमस्तु विष्णोरुरसि स्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदरवल्लभायै कमलालया नमोस्तु कान्ते दामो कमलेक्षणायै नमोस्तु, कमले नमोस्तु भूत्यै भुवनप्रसू नमोऽस्तु देवाधिविरर्चिताय नमोस्तु देवाधि नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन् हरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे मुरारी हृदये स्वरीं भजे सरसि जनयनी सरोजहस्ते धवलतरासुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनो दिग्दस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमसेषा लोकाधिनाथगृहिणी ममृताब्धिपुत्री हं त्रयी मयी त्रिभुवनमातरं गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुविभुदभाविताशयाः कनकधारास्तवं यश्च शङ्कराचार्यनिर्मितं त्रिसन्धम्य पठे नित्यं सकुबेर समो भवेत्